श्रीगणेशाय नमः अस्य श्रीऋणविमोचनमहागणपतिस्तोत्रमन्त्रस्य ऋषिः ऋणविमोचनमहागणपतिर्देवता अनुष्टुप्छन्दः ऋणविमोचनमहागणपतिप्रीत्यर्थे जपे विनियोगः ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलम् षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयन्तु न मामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकब्रह्मसनातनम् महाविघ्नहरं देवम् नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णम् शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णम् रक्तगन्धानुलेपनम् रक्तपुष्पै पूज्यमानम् नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णम् कृष्णगन्धानुलेपनम् कृष्णयज्ञोपवीतं च ऋणमुक्तये पीताम्बरं पीतवर्णम् पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णम् सर्वगन्धानुलेपनम् सर्वपुष्पै पूज्यमानम् नमामि ऋणमुक्तये एतदृणहरं स्तोत्रम् त्रिसन्ध्यं यः पठेन्नर षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः कृत्वा ऋणमुक्तो धनी भवेत्